जय महाराज। रम्या रामायणी कथा। अस्मिन् कलियुगे भगवत प्राप्तेः एकमेव साधनम् अस्ति भक्तिः। भक्त्याः प्राप्तिः भगवतः कथाश्रवणेन भवति। भवद्भ्यः सर्वेभ्यः भगवत् कथारसपानं कारयितुम् अस्माकं नडियाद नगरे योगीराज अवधूत श्री संतराम महाराजानां 94 उत्तर 100तमे समाधि महोत्सव निमित्ते संतराम मंदिर नडियादेन आयोज्यते। श्री संतराम महाराजानां दिव्य अखंड ज्योतिषः असीम कृपया तथा वर्तमान महंत श्री रामदास जी महाराजानां आशीर्वादेन लोक प्रसिद्ध कथाकार पूज्य मोरारी बापू वर्याणां श्रीमुखेन श्री राम कथा। आगच्छन्तु वयं सर्वे मिलित्वा रामचरित मानसस्य श्रवणेन तथा विविध सांस्कृतिक कार्यक्रमाणां दर्शनेन अस्माकं जीवनं धन्यं पवित्रं च करिष्यामः। दिनाङ्कः 1 फरवरीतः 9 फरवरी 25 उत्तर 2000तमं वर्षं। कथा समयः प्रातः 10 वादनतः 1 वादनम्। कथास्थलं लिम्बडा चौक संतराम मंदिरम नडियाद नगरम गुजरात राज्यम। जय महाराज।